ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरकोपाद्ययो योद्धुमधाम्बिकां स देवीं सरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमासुगैः सच्छिन्वदन्वा विरधो हतास्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य फफालनृपनन्दन ततो जग्राह शूलं च कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं स तथा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोच्छादा देव्यास्तामम्बिकाद्रुतम् हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साक्षिणत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोश्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्त्या निपत्य च मुकारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तदान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालास्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैरन्ये यमक्षयम् एवं संक्षीयमाने तु स्वसैन्ये महिषासुरः महिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य वसीर्यत
लाङ्गूलेन हतश्चाब्दः प्लावयामास सर्वतः। धृतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः। श्वासानिलास्ताः सतसो निपेतुर्नभसोचलाः। इति क्रोधसमाध्माता मापतन्तं महासुरम्। दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत्। साक्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरम्। तत्याजमहिषं रूपं सोऽपि बद्धो महामृधे। ततः सिंहो भवत्सद्यो यावत्तास्यां विकासिरः। छिन्नत्तित्तावत्पुरुषः खड्गपाणिरदृश्यत। तत एवाशु पुरुषं देवी चिच्छेदसायकैः। तं खड्गचर्मसार्धं ततः सोऽभून्महागजः। करेण च महासिंहं तं च कर्ष जगर्ज च। कर्षतस्तु करं देवी खड्गेन निरकृन्तत। ततो महासुरो भूयो माहिषं वपुरा स्थितः। तथैव क्षोभयामास त्रैलोक्यं सचराचरम्। ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम्। पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्धश्चासुरः सोऽपि बलवीर्यमदोद्धतः। विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान्। सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः। उवाच तं मदोद्धूतमुखरागकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणं मूढा मधु यावत् पिबाम्यहम्। मया त्वयि हतैत्रैव गर्जष्यन्ताशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्त्या सारूढातं महासुरम्। पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तास्तया निजमुखात्ततः। अर्धनिष्क्रान्त एवासी देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः। तया महासिना देव्या शिरश्चित्वा निपातितः। ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत्। प्रहर्षं च परं जग्मुः सकला देवतागणाः। तुष्टुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः। ॐ